ॐ श्रीपरमात्मने नमः अथ विष्णुसहस्रनामस्तोत्रम् यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे नमः समस्तभूतानाम् आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे वैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरश्शान्तनवं पुनरेवाभ्यभाषत युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुमन्तकं कमर्चन्त प्राप्नुयुर्मानवाशुभम् को सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्मसंसारबन्धनात् भीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नामसहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययम् ध्यायं स्तुवन्नमस्यश्च यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखातिगो भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चयन्नरः सदा परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्ययपिता यत सर्वाणि भूतानि भवन्त्यादि युगागमे यस्मिश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणुपापभयापहम् यानी ना मानीगा उडानी विख्यातानी महात्मना ऋषि भेप परिगीतानी तानी वक्ष्यामी भूताये ओम विश्वम विष्णुर्वशटकारो भूता भव्य भवत् प्रभुः भूतकृत भूत भूतात्मा भूत भावना पूतात्मा परमात्मा च मुक्तानाम परमागति अव्ययपुष साक्षी क्षेत्रज्ञ क्षर एवं योगो योग विदा नेता प्रधानपुर नारसिंह वपुश्रीमा के केशवपुरषोत्तम सर्वशर्वशिवस्थाणुर्भूताय संभव भाव भर्ताभव प्रभुरीश्वर स्वयं शंभुरादीत पुष्कराक्षो महावन अनादीनो धाता धातम अमेय ऋषिकेश प्रभु विश्वकर्मा मनुस्त स्थविरो ध्रुव अघ्राह्य शाश्वत लोहिताक्ष प्रतर्दन प्रभुतस्त्री क्या पवित्र मंगल परम ईशान प्राणद प्राणो श्रेष्ठ प्रजापति हिण्यगर्भो भूगर्भो माधव मधुसूदन विक्रमी धन्वी मेधावी विक्रमक्रम अनुतो दुराधर्श कृतज्ञकृतिरात्म सुश्वरेता प्रजाव अह संवत्सरो व्याल अज अजस्वर सिद्ध सिद्धि सर्वादिच्युता वृषाकियायात्माग विनसुता वसुवस्सुमना सत्य सत्मा संत समोघपुंडीकाशो वृषकर्मा रुद्रो बहुशिरा बभ्रुर् विश्वयो निःशुचिश्रवाः अमृतशाश्वतस्थाणुर्वरारोहो महातपाः सर्वगस् सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षकृता कृतः चतुरात्मा चतुर्व्यूहश्च चतुर्दष्ट्रश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदा जगदादिजः अनघो विजयो जेता विश्वयो निःपुनर्वसुः उपेन्द्रो वामनप्रांशुरमोघुचिरुर्जितः अतीन्द्रस्सङ्ग्रहःसर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपु श्रीमान् अमेयात्मा महादृध्रु महेश्वासो महीभर्ता श्रीनिवासतां गतिः अनिरुद्धसुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमन हंस सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपा पद्मनाभप्रजापतिः अमृत्युस्सर्वदृक्सिंह सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणश्चास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यसत्यपराक्रमः निमिषो निमिषसृग्वि वाचस्पतिरुधारदिः अग्रणिर्ग्रामणि श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षसहस्रपात् आवर्तनो निवृत्तात्मा संवृत्तः सम्प्रमर्दनः अहस्संवर्तको वह्निर् अनिलो धरणिधरः सुप्रसादप्रसन्नात्मा विश्वृग् विश्वभुग्भु सत्कर्ता सत्कृत नारायणो नर असंख्येय प्रमेयात्मा विशिष्ट शिष्ट कृच्छुचि सिद्धार्थ संकल्प सिद्धिद सिद्धि साधन वृषा ही वृषभो विष्णुष्वा वृषोदर वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूप शिपिविष्टप्रकाशनः ओजस्तेजोद्युतिधर प्रकाशात्मा प्रतापनः रुद्धस्पष्टाक्षरो मन्त्रंश चन्द्रांशुर्भास्करद्युतिः अमृतांशुद्भवो भानु शशबिन्दुस्सुरेश्वरः औषधं जगतः सेतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथ पवनपावनो नलः कामः कामकृत्कान्त कामकामप्रदप्रभुः युगादिकृ युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टशिष्टेष्ट शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतप्रथितप्राणप्राणदो वासवानुजः अपां धिनिरनिष्ठानम् अप्रमत् प्रतिष्ठितः स्कन्द धूर्यो वरदो वायुवाहनः वासुदेवो बृहद् भानुर् आदिदेव पुरन्दरः अशोकस्तारणस्तार शूरश्शौरिर्जनेश्वरः अनुकूलशतावर्त पद्मीपद्मनिभेक्षणः पद्मनाभोरविन्दाक्ष पद्मगर्भशरीरभृत् महर्धिर्वुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलशरभो भीम समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् विक्षरो रोहितो मार्गो हेतुर्दामोदर सहः महीधरो महाभागो वेगवान मिताशन उद्भवक्षोभ देंगर्भपरमेशर कर्ता गहनो गुह व्यवसायो व्यवस्थान संस्थन स्थानदोध्रुव पर स्पष्टस्तुष्टपुष्ट शुभे क्षण रामो विरामो विरजो मार्गो नेयो वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुषप्राणप्राणदप्रणवपृथुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरदोक्षजः ऋतु सुदर्शनकाल परमेष्ठीपरिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणु प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्थविष्ठो भूर्धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्रि क्षमक्षामः समीहनः यज्ञ ईज्यो महेजश्च क्रतुःसत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुव्रतस्सुमुखस्सूक्ष्म सुघोषः मनोहरोजितक्रोधो वीरबाहुर्विधारणः स्वापनस्वशो व्यापि नैकात्मा नैकर्मकृत् नैका वत्सरो वत्सलो वत्सि रत्नगर्भोधनेश्वर धर्मगुधर्मकृदर्मी सदसक्षरम्क्षर अविज्ञाता सहस्रांशुर्धाता गभस्थिने सत्वस्थ सिंहो भूतमहेशर आदिदेव महादेव देवेशो देंगु उत्तरो गोपतिर्गोप्ता ज्ञानगम्यपुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोमृतपः सोम पुरुजित्पुरुसत्तमः विनयो जयः सत्यसन्धो दाशार्हस्सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दोमितविक्रमः अम्भोनिधिरन्तात्मा महोदधीशयोऽन्तकः अजो महार्हस्वाभाव्यो जितामित्रप्रमोदनः आनन्दो नन्दनो नन्द सत्यधर्मात्रिविक्रमः महर्षिकपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाश्रृङ्गकृतान्तकृद् महावराहो गोविन्द सुषेणकनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेधास्वाङ्गोजितकृष्णो दृढसङ्कर्षणोच्युतः वरुणो मारुणो वृक्ष पुष्कराक्षो महामनाः भगवान् भगः नन्दी वनमाली आदित्यो ज्योतिरादित्यसहिष्णुर्गतिसत्तमः सुधन्वाखण्डपरशुर् दारुणो द्रविणप्रदः <coughs> दिविस्पृक्सर्वदृग्व्यासो वाचस्पतिरयो निजः त्रिसामासामगस्साम निर्वाणं भेषजम्बिषक् संन्यासकृच्छमश्शान्तो निष्ठाशान्तिपरायणम् शुभाङ्कश्शान्तितस्रष्टा कुमुदकुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रिया अनिवर्तीनिवृत्तात्मा संक्षिप्ता क्षेमकृच्छिवः श्रीवत्सवक्षाश्रीवास श्रीपतिश्रीमताम्बरः श्रीदश्रीश्रीनिवास श्रीनिधिश्रीविभावनः श्रीधर श्रीकरश्रेय लोकत्रयाश्रयः स्वक्षस्वङ्गस्तानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्नसंशयः उदीर्णश्चर्वतश्चक्षुर् अनीशशाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकश्शोकनाशनः अर्चिस्मान् अर्चितकुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथ मितविक्रमः प्रद्युम्नोमितविक्रमः वीर शौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशव केशिहा हरिः कामदेव कामपाल कामी कान्तकृतागमः अनिर्देश्य वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकु। ब्रह्मकृद्ब्रह्म ब्रह्मब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णपूरयिता पुण्यपुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिसत्कृतिस्सत्ता सद्भूतिस्सत्परायणः शूरसेनो यदुश्रेष्ठसन्निवासस्सुयामुनः भूतावासो वासुदेव नीलयो नलः दर्पहा दर्पदो दृप्तो दुर्धरोऽथ पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिरव्यक्तशतमूर्तिश्शताननः एको नैकस्सवः क् यत्तत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरहाविषमः शून्यो हृताशीरचलश्चलः अमानीमानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा सुमेध मेधजोधन्य सत्यराधर तेजोवृषोद्युतिधर सर्वशस्त्र भृतांवर प्रग्रहो निग्रहो व्यग्रो नईक श्रृंगो गदाग्रज चतुमूर्ति्यूहश्चतुर्गति चुरात्म चतुर्भव चतुर्वेद विदात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्ग सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवस् सुन्दरस्सुन्दो रत्ननाभस् सुलोचनः अर्को वाजसनश्रुङ्गी जयन्तस्सर्वविजयी सुवर्णबिन्दुरक्षोभ्य सर्ववागीश्वरेश्वरः महारुदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दः कुन्द पर्जन्यपावनोऽनिलः अमृताशोऽमृतवपुस्सर्वज्ञस्सर्वतोमुखः सुलभ सुव्रत सित्रुजिश्शत्रुतापन न्यग्रोधो दुबरोत्त्थश्चाणुरांध्र निषूदन सहस्राचिश सप्तजिह सप्त सैधस अमूर्तिरनोचित भय हृद्भयनाशन अणुर्बृत्कृशस्थूलो गुणर्भृन्नीर्गुण महान् अधृतस्वधृतस्वास्य प्राग्वंशो वंशवर्धनः भारभृत्कथितो योगी सर्वकामदः आश्रमश्रमणक्षाम सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियमो यमः सत्त्ववांसात्विकस्सत्य सत्यधर्मपरायणः अभिप्रायप्रियार्होर्ह प्रियकृत्प्रीतिवर्धनः विहायसगतिर्ज्योति सुरुचिर्हुत भुग्विभुः रविर्विलोचनसूर्य सवितारविलोचनः अनन्तो हुत भुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदा मर्षि लोकाधिष्ठानमद्भुतः सनात् सनातनतमकपिलकपिरप्ययया स्वस्तिधस्वस्ति कृत्स्वस्ति स्वस्ति भुक् स्वस्ति, स्वस्ति, भुक स्वस्ति दक्षिणः अरोद्रकुण्डलीचक्रीविक्रम्युर्जितशासनः शब्दातिघः शब्दः सः शिशिरशर्वरीकरः अक्रुरपेशलो दक्षो दक्षिणक्षमिणाम्बरः विद्वत्तमो वीतभय पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतीः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनपर्यवस्थितः अनन्तरूपोऽन्नन्तश्रीर्जितमन्युर्भयापहः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनाधिर्भूर्भुवो लक्ष्मि सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासप्रजागरः सत्पथाचार प्राणदप्रणवपणः प्रमाणं प्राणनिलय प्राणभृत्प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवः स्वस्तरुस्तार सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यद्न्य यज्ञाङ्गो यज्ञवाहनः यद्न्य यज्ञभृद्यज्ञकृद्यज्ञि यज्ञभुग्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्य मन्नमन्नाद एव च आत्मयो जातो वैखानः सामगायनः देवकीनन्दनस्रष्टा क्षितिशपापनाशनः शङ्कभृन्नन्दकीचक्री शार्गधन्वागदाधरः रथाङ्गपाणिरक्षोभ्य सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नम इतिदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानां अशेषेण प्रकीर्तितं य इदं शृणुया नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमूत्रे हच मानवः वेदान्तगोब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैशोधनसमृद्ध स्याच् क्षुद्रस्सुखमवाप्नुयात् धर्मार्थी धर्मम् अर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजां सदोत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशप्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयप्राप्नोत्तनुत्तमं न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः रोगार्थो मुच्यते रोगात् बद्धो मुच्चेत बन्धनात् भयान्मुच्चेत भीतस्तु आपदः दुर्गाण्यतितरत्याशु पुरुषपुरुषोत्तमं स्तुवन्नामसहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्मसनातनं न वासुदेवभक्तानाम् अशुभं विद्यते क्वचित् जन्ममृत्युजराव्याधि व्याधि भयं नैवोपजायते इमं स्तवमधियान श्रद्धाभक्तिसमन्वितः भक्तिसमन्वितः श्रीधृतिस्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न ना लोभो नाशुभा मतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे दौः सचन्द्रार्कनक्षत्रा खं दिशो भूर्महो दधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुरगन्धर्वं स यक्षो रगराक्षसम् जगद्वशे वर्ततेदं कृष्णस्य चराचरम् इन्द्रियाणि मनोबुद्धिं सत्वं तेजो बलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामाचार प्रथमं परिकल्पते आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवं योगो ज्ञानं तथा साङ्ख्यं कर्मच च वेदाशास्त्राणि विज्ञानम् एतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रिलोकान् भूतात्मा भोङ्क्ते विश्वभुगव्ययः इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितं पठेद्य ईच्छेत्पुरुष श्रेयप्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभवाप्ययं भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् ॐ तत्सदिति श्रीमहाभारते शतसाहस्र्यां संहितायां